बारिश तो नहीं होगी। खाली गिरा ठंड हो रहा था। ये हाँ वो जो छिड़कने वाला था उससे। नहीं नहीं यहाँ से ले गए तो ले गए। मंगलाय तनो हरिः। ॐ अपवित्रः पवित्रो वा सर्वावस्थां गतो विवा यः स्मरेत पुण्डरीकाक्ष सा बाह्याभ्यन्तरः शुचे। ॐ पुण्डरीकाक्षः पुनात। ॐ पुण्डरीकाक्षः पुनात। ॐ पुण्डरीकाक्षः पुनात। त्रियात्मन। ॐ केशवाय नमः। केशव पुनात। ॐ नारायणाय नमः। नारायण पुनाद। ॐ माधवाय नमः। माधव पुनाद। ॐ ऋषिकेशाय नमः। गोविन्दाय नमो नमः। हस्तौ प्रक्षाल्य पावित्रं कुरुचासनम्। ॐ पावित्र्यधारणं शिखाबन्धनम्। ॐ सिद्धिरूपेण महामाय दिव्यतेजसंविते तिष्ठ देवी शिखा मध्ये तेजो विद्यं कुरुष्व मे। ॐ स्वस्ति न इंद्रो वृद्धस्रवा। पूजनम पृथ्वी माता का ध्यान कर लीजिएगा, हाथ में अक्षत पुष्प लेकर के। ॐ पृथ्वी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारय मां देवीं पवित्रं कुरुचासनम्। ॐ पृथिव्यै नमो नमः। में पुनः हाथ में अक्षत पुष्प लेकर के मंगल पाठ करिएगा। हरि ओम मा ओम आनो भद्राः क्रतवो जन्तु विश्वतो दधासो अपरीदासो द्विधा देवानो जथा सदमिदवृधे असन्न प्राइव रचितारो दिवे दिवे देवानां भद्रा समर्थयूयतां मा देवानागुं निवर्ततां मा देवानागुं जगमभसेधिमा वयं देवानयायो व्रतरध्वजे माता वृतपे तद्विदा देवो तदग्रावाणः सोमसुतो मयो भुवतुविनाशलुतं जगळ्याजीवं मा तमेशानं जगतस्थसुखस्वादिं दयञ्जनवममसे हूमहे वयं मा भोखानो यथा वेदसां सद्वृधे रक्षिता पायुरत राजतन्त्रक्षमातुर्माता सविता सप्रहावसे देवादिवन्दनः इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः, ग्रामदेवताभ्यो नमः, स्थानदेवताभ्यो नमः, सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो नमः। ओम भूर्भुवस्सुः सिद्धबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। पुनः हाथ में अक्षत पुष्प लेकर के गणेश भगवान के द्वादश नाम वस्तुओं का ध्यान करिएगा। युग स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः ईशानन्दीवरस्यां मुहूर्तस्थौ जनार्दनः। यत्र योगेश्वरा कृष्णो यत्र पार्थो धनुर्धरः तत्श्रीविजयो भूतिर्दुर्वानेतिर्मतिर्मम। अनन्या सिद्ध्यन्तो मामे जनः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं महाम्यहं। स्मृतिः सकलकल्याणं भाजनं मित्रजायते वर्षं गमनं नित्यं भजामि शरणं हरिं। सर्वेषु आरम्भकालेषु त्रिस्ति भुवनेश्वराणीषु सर्वतः। ॐ भूर्भुवस्सुः श्रीगणेशाम्बिकाभ्यां समर्पयामि गन्धाक्षरपुष्पं समर्पयामि। अथ संकल्पः हाथ मान के पत्ते में अक्षर। भारतदेशे भरतखण्डे आर्यावर्तदेशान्तर्गते छत्तीसगढराज्यप्रदेशान्तर्गते श्री धमतरी जिलायां धमतरी ग्रामे सुस्थाने श्री शक संवत 1986 अद्य कलिसंवत 5126 विक्रम संवत 2081 क्रोधे नाम संवत्सरे श्री दक्षिणायणे शरद ऋतौ महामंगल्य प्राप्त लक्ष्म्याः चिर काल संरक्षणार्थं सकल मनोप्रेषितः कामना संसिद्ध्यर्थे लोके सभायां राजद्वारे व्यापारे व सर्वत्र यशो विजयलाभादि प्राप्त्यर्थं यजन्मनि जन्मान्तरे वा सकल दुरितशमनार्थं मम सभायास्य श्रीमद्भागवत महापुराणाय च ग्रन्थप्रान्ते चतुर्थदिवसस्य प्रातःकाल वेलायां पूजायां च गौरीगणेशपूजनं चाद्य प्रान्ते श्रीसरसदेवता पूजनं चाद्य प्रान्ते षोडशमातृका पूजनं चाद्य प्रान्ते पितृपूजनं प्रत्यपूर्वकल्याणार्थे अद्य मम मनोकामनाः सिद्ध्यर्थ। अपना जो भी मनोकामना अपनी मनोकामना को ले लीजिएगा। श्री गणेशाम्बिकयोः आहम बोले आहम करिष्ये। ओम जगृतमदे मनः शिवसङ्कल्पमस्तु शुभं संकल्पः शुभं करोति संकल्पः। ओम घण्टस्थायै नमः गरुडायै नमः। ध्यानार्थे षोडशोपचारार्थे गन्धाक्षतपुष्पं समर्पयामि। ओम शङ्खस्थायै नमः। ध्यानार्थं श्री षोडशोपचारार्थे गन्धाक्षतपुष्पं समर्पयामि। अद्य अपरान्ते हस्ते अक्षतानि गृहीत्वा गणेशाम्बिकयो ध्यानमावाहनम्। हाथ में पुष्प लेकर के गणेश भगवान और माता गौरी का ध्यान करिएगा। सो पूर्ण की जय काज, सो पूर्ण की जय काज। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृतं भद्रायै नियतः प्रणतास्मदा। मुखे आचमनीयं सर्वाङ्गे स्नानीयं सो समर्पयामि। अद्य प्रान्ते पञ्चामृत स्नान आं भवसरितः पञ्चामृत स्नानं समर्पयामि। भो श्री गणेशामि सन्निधं कुरु। ॐ भूर्भुवस्सुः गणेशाम्बिकाभ्यां नमः। स्नान्ते अद्य प्रान्ते वस्त्रान्ते आचमनीयं जलं समर्पयामि। श्री गणेशाम्बिकाभ्यां नमो नमः। यमां पवित्र प्रजापतेर् सहज पुरोस्तात् आयोष्यमग्र्यं प्रतिमां च शुभ्रं यज्ञोपवीतं बलमस्तु तेजा। ओम भूर्भुवस्सुः श्री गणेशाम्बिकाभ्यां नमः। श्री गणेशाय नमो नमः। यज्ञोपवीतान्ते आचमनीयं जलं समर्पयामि। यज्ञोपवीतान्ते भ्रान्ते चन्दन। ॐ त्वां गन्धर्वाखनस्त्वां इन्द्रस्त्वां बृहस्पतिः त्वामौगधे सोमो राजध्वनिक्ष्मदामुच्यतः। ॐ भूर्भुवस्सुः श्री गणेशाम्बिकाभ्यां नमः। चन्दनानुलेपनं समर्पयामि। भ्रान्ते अक्षतोर्पुष्प अक्षताशास्त्रु श्रेष्ठा कुङ्कुमाता सुवितामयः निमित्तां मुद्दग्र्याणां परमेश्वरा। ॐ मोखदेहि पुष्पमालां च समर्पयामि। श्रीगणेशाम्बिकाभ्यां नमो नमाद्य क्रान्ते दुर्वा ॐ काण्डात् काण्डात् पुरहन्ति पुरुषा पुरुषस्परि एवानु दुर्विपृतहस्तेन च दूर्वाङ्कुरान् समर्पयामि। श्रीगणेशाय नमो नमः। अद्य प्रान्ते सिन्दूर ॐ सिन्दूरं सौवनं रक्तं सौभाग्यं रघुवर्धनं सुगतं कामदस्यैव सिन्दूरं प्रतिकृतां सिन्दूरं समर्पयामि। ॐ भूर्भुवस्वः श्रीगणेशाम्बिकाभ्यां नमः। ॐ सुगन्धिद्रव्यं समर्पयामि। श्रीगणेशाम्बिकाभ्यां नमो नमः। धूपबत्ती और दीपक। धूरसि धूरु धूर्वन्तं जोस्मान् धृतं धूर्वामह देवानामसि वनितमगं सनितमं प्रवितमं ऋचतमं देवहूतं माधूपं समर्पयामि। दीपं दर्शयामि। दीप दिखा दीजिएगा। ॐ अग्निर्ज्योति ज्योतिरग्नि स्वाहा सूर्यो ज्योति ज्योति सूर्यो स्वाहा अग्निवर्चो ज्योतिवर्चो स्वाहा ज्योति सूर्यो सूर्यो ज्योति स्वाहा। ॐ भूमृतिसहस्रोतां तथा लोकान् कल्पयन् नैवेद्यं निवेदयामि। नैवेद्यान्त्यद्य प्रान्ते आचमनीयं जलं समर्पयामि। जल डाल दीजिएगा। प्राणाय स्वाहा समानाय स्वाहा उदानाय स्वाहा व्यानाय स्वाहा समानाय स्वाहा मध्ये मध्ये वाणीय मुद्राभोजनं समर्पयामि। करोदर्थक ॐ स्नाते श्री गणेशाम्बिकाभ्यां नमः। मुख वासार्धनाय जगदिताय नागाननाय श्रुतय विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। त्वं वैष्णवी शक्तिरनन्तवीर्य विश्वस्य बीजं परमाशिमाया सम्मोहितं देवि समस्तमेतत् तं वै प्रसन्ना भूयमुक्तहेतुः। ॐ पूर्वस्व श्रीगणेशाम्बिकाभ्यां नमः। प्रार्थना कोटि अक्षतान् समर्पयामि। नमस्करोमि। जल ले लीजिए हाथ में। बोलिए अनेन कृतेन पूजनेन गणेशाम्बिकाभ्यां न प्रियन्तां देवौ समावर्तता बुद्ध्यां भूमि श्रोतां तथा लोकान् कल्पयन्। पुनः जल दे दीजिएगा। ॐ मध्ये मध्ये पानीयम् आचमनीयं जलं समर्पयामि। श्री अद्य प्रान्ते आवाहित देवी देवताभ्यो नमो नमः। अथ प्रार्थयेत। प्रार्थना कर लीजिएगा हाथ में अच्छे पुस्तक लेकर के। देवदानव संवादे मध्यमाने महादो उत्पन्नोऽसि तदा कुम्भं विदतो विश्वासयं सर्वतीर्थानि देव जलदान सदा पूर्वस्वां खड्गं चक्रगते सुचापरिघं शूलं कुसुण्डं शिरः शङ्खं सन्दधिं मृत्नयनां सर्वाङ्गभूषावृतां नीलास्मादुतिमासपादस्कां सेवये महाकालिकां रामस्तौ हरो कमलजोहन्तं मधुं कैटभं भूर्भुवस्व। श्री आवाहित देवी देवताभ्यो नमः। प्रार्थना कोटिस्थानं समर्पयामि। अद्य हाथ में जल ले लीजिए। अनेन कृतेन भोजनेन कर्मणेन श्री कलश देवताभ्यो नमः। धर्माधिकसुधारा प्रियंतां नाम डाल दीजिएगा। पुनः हाथ में प्रसीद प्रभो मन्मथारे नयावादुमानाथ पादारविन्दं भजन्ति हलोके परे वानराणां न तावत् सुखं शान्ति संतापनाशं प्रसीद प्रभो सर्वभूतादिवासं न जानामि योगं जपं नैव पूजा न तो सदा सर्वदा तव्यतोभ्यं जरा जन्म दुःखौघं तातप्यमान प्रभो पाहि करावन्तु सर्वे ग्रहासा करावन्तु। मंडल देवताभ्यो नमो नमः। ध्यानार्थे सर्वचारार्थे गन्धाक्षरपुष्पं निवासवासा परविद्याकार पितृदेवतायै नमः। अक्षत पुष्प अमुक्तास्याश्रुश्रेष्ठा कुङ्कुमादा सुशोभिता मया निवेदिता भक्ताग्रहणां परमेश्वराक्षरां पुष्पं पुष्पमालां समर्पयामि पितृदेवतायै नमः। चंदन दे दीजिएगा, सिंदूर डोली सब दे दीजिएगा, अभी रोला। ॐ त्वां चन्द्रवाकनस्त्वां त्वां मुखदेशो राजा तस्मादमुच्यता चन्द्रान्ते प्रान्ते सिन्दूरं समर्पयामि। सिन्दूरान्ते प्रान्ते अबीर गुलाल। ॐ अहिर्भोगे प्रज्योतिं भावजाहेतिं परमाधिमानस्तन्विश्ववायुनान् विद्वान् परिपात विशदानानं द्रव्याणि समर्पित देवताय नमो नमः। अद्य प्रान्ते धूप दीपक दिखा दीजिएगा। दीप धूपक शनितमं परपितमं दृष्टतमं देहूतं धूपं समर्पयामि। दीपं दिखाने के बाद दीपक दिखा दीजिएगा। ओम अग्नि ज्योति ज्योति अग्नि स्वाहा सूर्य ज्योति सूर्य स्वाहा अग्नि ज्योति ज्योति। हस्तौ प्रक्षाल्य नैवेद्यं निवेदयामि। आभ्यः आसीदन्तरिक्षगुंशिश्रौद्यौ समार्जितापद्भ्यां भूमिसहस्रोतां तथा लोकालकलवयन्ना नैवेद्यं निवेदयामि। भूपुत्रदेवतायै नमः। जल डाल दीजिएगा। मध्य मध्य पानीय मुद्रा भोजनं समर्पयामि। अन्नं जलं समर्पयामि। अद्य प्रान्ते ॐ श्री पितृदेवतायै नमः। ॐ श्री पूर्वज कल्याणार्थे ध्यानार्थे प्रार्थना कोटि अक्षतान् समर्पयामि। नमस्करोमि। बोले पितृदेवता भगवान की जय। गौब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। गौब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। बोले ब्राह्मण भगवान की जय। दीपक में भी बना लीजिए। श्री भागवत भगवान की है आरती, पापियों को पाप से है तारती। श्री भागवत भगवान की है आरती, पापियों को पाप से है तारती। ए अमर ग्रंथ ए मुक्ति पंथ ए पंचम वेद निराला, नव ज्योति जगाने वाला। ए अमर ग्रंथ ए मुक्ति पंथ ए पंचम वेद निराला, नव ज्योति जगाने वाला। हरि नाम यही हरि धाम यही, हरि नाम यही हरि धाम यही, यही जग मंगल की आरती, पापियों को पाप से है तारती। श्री भागवत भगवान की है आरती, पापियों को पाप से है तारती। ये मधुर बोल जग पंद खोल, सन्मार्ग दिखाने वाला, बिगड़ी को बनाने वाला। ये मधुर बोल जग पंद खोल, सन्मार्ग दिखाने वाला, बिगड़ी को बनाने वाला। श्री राम यही घनश्याम यही, श्री राम यही घनश्याम यही, प्रभु महिमामय की आरती, पापियों को पाप से है तारती। श्री भागवत भगवान की है आरती, पापियों को पाप से है तारती। ए शांति गीत पावन पुनीत, पापों को मिटाने वाला, हरि दरस कराने वाला। ए शांति गीत पावन पुनीत, पापों को मिटाने वाला, हरि दरस कराने वाला। ए सुख करनी ए दुख हरनी, ए सुख करनी ए दुख हरनी, श्री मधुसूदन की आरती, पापियों को पाप से है तारती। श्री भागवत भगवान की है आरती, पापियों को पाप से है तारती, पापियों को पाप से है तारती। कर्पूरी गौरम करुणावतारम संसार सारम मुनीन्द्रहारम सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धु च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव, त्वमेव सर्वं मम देव देव। हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे। बोले गणेश भगवान की जय। पुष्पांजलि कर लीजिएगा आरती दी। चलिए। महिमानः सचन्द्रा पूर्वे साध्याः सन्ति देवाः। हरिः ओम एकदन्ताय विद्महे वर्कतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। हरिः ओम दशवरसाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। सेवन्तगामकुलचम्पकपाडलाब्जै पुन्नामजालकरवीररसालमुष्वै बिल्वप्रवाह तुलसीदलमञ्जरेवे तां पूजयामि जगदीश्वरमेव प्रसीद। नानासुगन्धपुष्पाणि यथा कालोऽधि भवानि च पुष्पाञ्जलिर्मया दत्त गृहाणा परमेश्वरा गृहाणा परमेश्वरा मन्त्रपुष्पाञ्जलि समर्पयामि श्री प्राणपुरुषोत्तमाय नमः। क्षमा प्रार्थना कर लीजिएगा। पुष्प लेकर के आवाहनं न जानामि तवार्चनं पूजां चैव न जानामि क्षम्यतां परमेश्वर। मंत्रहीनं क्रियाहीनं भक्तहीनं सुरेश्वर यदि पूजितां मया देवा परिपूर्ण तदस्तु मे। ओम श्री प्राणपुरुषोत्तमाय नमः। क्षमा प्रार्थना को स्थान समर्पयामि। बोले गणेश भगवान की, बोले वृंदावन बिहारी लाल की, बोले राधा रानी सरकार की, बोले श्रीमद् भागवत महापुराण की, बोले शंकर भगवान की, बोले हनुमान जी महाराज की, बोले शीतला मैया की, बोले साईनाथ जी महाराज की। धर्म के अधर्म का, प्राणियों में विश्व का, गौ हत्या, भारत माता के, वैदिक सनातन धर्म के, वैदिक सनातन धर्म के। नमः पार्वती पतये। हर हर महादेव शंभो। काल हर, दुख हर, दारिद्र हर, रोग हर, भय हर, कष्ट हर, हर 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 महादेव शंभो। जय श्री राधे, जय श्री श्याम। ओम पवित्रा पवित्रो वा सर्वावस्थां सावधान पुनातः। ओम मंगलं भगवान् विष्णुः मंगलं वरलध्वजा मंगलं पुंडरीकाक्षं मंगलाय तनो हरिः। ओम हाथ जोड़ लीजिए और शंकर भगवान का ध्यान करिएगा। हरि ओम। ओम ध्याये नित्यं महेशं रजतगण्डिभं चारुचन्द्रावतं मध्यं विश्वबीजं निखिलभयरं पञ्चोक्तं त्रिनेत्रं भूर्भुवः सदा शिवाय नमो नमः। डाल दीजिएगा, जल डाल दीजिए थोड़ा सा उसी में से। हाँ। ओम पाद्योपाद्यं समर्पयामि दीर्घं मुख्यात्मनं सर्वांग स्नानं समर्पयामि। थोड़ा सा वो श्रृंगी उरंगी नहीं है का अभिषेक करने वाला जो होता है क्या? अच्छा वो नहीं, मन के रोही महाराज तुम्हारे मन जगह हम हटे नहीं। मुख नाम अमुक अपना नाम इतना गोत ले लीजिएगा। बोलिए श्रीमद् भागवत लोक कल्याणार्थे समस्त परिवार लोक हित कल्याणार्थे श्री भगवते सांब सदाशिवाय रुद्राभिषेक करिष्ये। सहस्रपात सभूमिगुं सर्वतस्मृतवात्यातिष्ठं दशाङ्गुलं मा पुरुष एवेदगुं सर्वं यद्भूतं रक्षभाव्यं मः। उताप्स्येशानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्ञायांश पूरुषः पादो संस्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वौदैतपुरुषः पादोसेह भवत्पुनः ततो विकुण्डक्रामत्सासनानसने अभि ततो विराडजायत विराजो अधिपूरुषः स जातो अतिरिचत पश्चात् भूमिमतो पुरः तस्माज्ज्ञा सर्वभूताः संवृतं बृहदाजं मा पशोस्तांसक्रे वायव्यानारण्या ग्राम्याश्च तस्माज्ज्ञा सर्वभूतानि च सामानि जग्निरे छन्दायुग्निरे तस्मादस्मादस्माद्यजायत तस्मादस्वाजायन्त ये के चोभयादतः गावः जग्निरे तस्मात्तस्माज्जाता अजावयः तं जगदम्बरैक्य प्रोक्षन् पुरुषं जातमग्रतः तेन देवाय जन्तसाध्यारिक्यस्य जतपूरुषं बदधो कदधाभ्यकल्पयन्नामुखं किं स्यासेदिकं बाहो किमोरुपादाौ चेते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्याकृतः उरुतस्य जद्वस्य पृथिव्यागुं शूद्रो अजायता चन्द्रमा मनसो जातः सक्षोः सूर्यो अजायता सूत्राद्वायुस्य प्राणस्य मुखादग्निरजायतः नाभ्य आसिदन्तरिचगुं शिष्णौद्देवौ समवर्तता पद्भ्यां भूमृदिशा स्रोतान् तथा लोकान् कल्पयन्ना नित्यवृखेण हविखा देवन्तर्जायमानो तथा विजायते सजनं प्रसन्धिरत्मेन शत्रुभुवनानि विश्वाजो देवात्पतिज्योतिपुराणा पूर्वो जो देव्यो जातो नमो रुचाय ब्राह्मणचं ब्राह्मण जनन्त देवागृत्य ब्रुवन्नस्तिं ब्राह्मणस्य देवसन्नस्य पत्यां होरात्रे पाशुचरणं निखाळः सर्वलोकं मयिखाळः। हरिः ओम। ओम नमः रुद्रमन्यवतो दिग्वे नमः वाव्यमुत्ते नमः जाते घोरा पापकासने तया न सरस्वती सन्ता विचारपसीः। दूसरे करा दीजिए। जातिर् शिवतनूरघोरा पापकासिनी तया नस्तनमसन्तमया गिरि सन्ता विचाकसीः जाने खुङ्गिसन्तस्तकृतविर्हस्तवे शिवाङ्कृतां कुर्मविंसेः गुरुखं जगदा शिवेन वचसा त्वाङ्घ्रिसाक्षा वदांसिधानः सर्वं मे चादक्षं सुम्ना असदद्यौ सददेवता प्रथमो दैव्यो विगत अहिसां सर्वाजं भयन्तमासुधान्यो परासुवा असौ जाताम् उर्धवप्रोसुमङ्गलः जयचैनं देहं सदजं एकागुं सहस्रयोजने धन्वान् तन्मसि यत्पूरकं यदुकदगुणं न ॐ भूर्भुवस्वस्ति उत्संवसदा शिवाय नमः। डाल दीजिए बोल। बोल शंकर भगवान की जय। विस्को किसी आयं मातरं पितरं स्वाहा ॐ भूर्भुवस्सनन्दीश्वराय नमो नमः। पूजा इसको हटा दीजिए, शंकर जी को उठा करके इसी हाथ बस उसी में रख दीजिए। रुक जाइए, रख दीजिए ऐसे। हाँ, सहजं पुरस्तादायुषमग्रं प्रतिमं शुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतान्ते प्रान्ते वस्त्रं समर्पयामि। बस ऐसे कर दीजिए। चंदन लगाइए बढ़िया से अच्छे से। डाढ्यं सुमनोहरं लेपनं सुरश्रेष्ठ चंदनं प्रतिकृतां चंदनं नंदी बाबा को भी चंदनं समर्पयामि। श्री नंदीश्वराय नमः। श्री भूतसांब सदा शिवाय नमो नमः। अभी आप हाथ लगाते रहिए, हाथ लगा दीजिए ऐसे पूरा, ऐसे कर दीजिए। हाँ, ऐसे पूरा चढ़ाइए पूरा सा। ओम चंदनं लेपनं समर्पयामि। चंदनान्ते क्रान्ते पुष्पं समर्पयामि। पुष्प जोष्माधूपं समर्पयामि। दीपान्ते धूपान्ते आचमनीयं जलं समर्पयामि। भोले शंकर भगवान की जय। छोटी सी आरती कर लीजिए। तेल दो अग्निरजायतः कर्पूरिगौरं करुणावतारं वसन्तं हृदयारविन्दे भावं भवानी। खड़े करके, खड़े होकर के सहितं नमामि। त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव। ओम श्री भूर्भुवः भगवते सांब सदा शिवाय नमः। आरार कृत्यं समर्पयामि। चलिए आचमन कर लीजिए। थोड़ा सा इस हाथ से। बैठ जाइए। इसको आरती ले लो। श्री भगवती सांब सदस्य बोलिए। अनेन अनेन श्री श्री भगवते भगवते सांब सांब सदाशिवाय सदाशिवाय महाभिषेक महाभिषेक संपूर्णस्य संपूर्णस्य द्रव्य द्रव्य दोष एक यस्य दक्षिणा दक्षिणा अत ब्राह्मण द्वारा ब्राह्मण द्वारा अहं सपरिवारस्य सपरिवारस्य सपत्नीको सहितस्य सपत्नीको अहं अहं करिष्ये। करिष्ये। शासन चढ़ा दीजिए। ओम जगतो दुर्दंतसंकल्पमस्तु। बोले शंकर भगवान की जय, भोले नंदीश्वर भगवान की जय, बोलिए पार्वती मैया की जय, जय जय श्री राधे श्याम। प्रणाम कर लीजिए। अब भैया। हाँ।